येनाक्षरसम्माम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रौत्रार्धं तीक्ष्णैर्पुण्यैर्महर्षिभिरहर्निवं तौष्टुल्यमानौ च गुणाभिमुख्य। सर्वेभ्यः सुप्रभातम्। अद्यतनवर्गस्य आरम्भं कुर्मः। अस्माकं विषयः अस्ति इदानीं गतदिवसे वयं कियत्पर्यन्तम् आगतवन्तः? अग्रे गच्छामः। इतः हनो वा यद्वधश्च वक्तव्यः इति वार्तिकमपि वयं दृष्टवन्तः। तदनन्तरं तत्र वयम् उदाहरणानि अपि दृष्टवन्तः। यदा हनुधातोः तत्र वधादेशः भवति, यत् प्रत्ययः अपि विकल्पेन भवति इति वयं दृष्टवन्तः। तदनन्तरं वयं तत्र वैकल्पिकं रूपं तत्र दृष्टं, तत्र वध्यः इति रूपं वयं दृष्टवन्तः। वध्यः इति यत् प्रत्ययान्तः शब्दः, तत्र वैकल्पिकनियमानुसारं पुनः तत्र ऋहलोर्ण्यत् इति सूत्रेण तत्र ण्यत् प्रत्ययः अपि भवति। वक्ष्यमाण ण्यत् इति अग्रे ऋहलोर्ण्यत् इति सूत्रं तु आयाति एव। घात्यः इति रूपमपि प्राप्तं। तर्हि हनुधातोः कृत्यप्रत्यये यत् प्रत्ययः भवति चेत् वध्यः इति रूपं भवति। अनन्तरं यदि ण्यत् प्रत्ययः भवति चेत् घात्यः इति रूपं भवति। समानः अर्थः, परन्तु रूपद्वयं वैकल्पिकम् इति तावत्पर्यन्तम् अस्माकं विषयः तत्र अस्माभिः उक्तः अस्ति। तदनन्तरं पुनः अग्रिमं सूत्रमस्ति, तत्र पोरदुपथात् इति अग्रिमं सूत्रं। तत्र पोः अदुपथात् इति द्विपदं सूत्रं। पोः अदुपथात् इति अस्ति। पोः इति पु इति इत्यस्य पंचमी एकवचनं। पु इति उदित् पवर्गः इत्यर्थः। पु इति पवर्गः, पोः इत्युक्ते पवर्गात् इत्यर्थः। पंचमी एकवचनं। तत्र अत उपथा यस्य सः इति अदुपथः इति द्वितीयः शब्दः। अदुपथात् इति अस्ति। अदुपथात् इत्युक्ते अत् उपथा यस्य सः इति बहुव्रीहि समासः। अत् इत्युक्ते ह्रस्व अकारः। तपरकरणं तत्र अस्ति। अत् इति ह्रस्व अकारः। तर्हि अत् उपथा यस्य सः अदुपथः, तस्मात् अदुपथात् इति पंचमी एकवचनं। तस्मात् अदुपथात् इति पंचमी एकवचनं। तर्हि एवं पदद्वयं। पोः इति पवर्गात् इत्यर्थः। अनन्तरम् अदुपथात् इति अचः परस्य इति तु अस्ति। तत्र अचः इति अस्ति। तत्र अचः इति तत्र अचोयत् इति सूत्रात् अचः इति अनुवर्तते। कृत् कृदतिं इति सूत्रात् कृत् इति च अनुवर्तते। अनुवृत्तिद्वयं तत्र एवमस्ति।
तर्हि एवं स्वीकृत्य अन्ये सर्वे अधिकाराः तत्र तु भवन्त्येव धातोः इति अधिकारः भवति, कृत्याः इति अधिकारः भवति, आद्युदात्तः भवति, प्रत्ययः परश्च, एते सर्वे अधिकाराः सामान्यतः भवन्त्येव अस्मिन् प्रकरणे। तद् वारं वारं वक्तव्यं नास्ति, भवन्तः यदा स्क्रीन् तः द्रष्टुं शक्नुवन्ति। तर्हि तत्र एवं नियमः अस्ति, पश्यामः। कश्चन धातुः तः पवर्गस्य पवर्गान्तात् धातोः इत्यर्थः। पोः धातोः इत्युक्ते पवर्गान्तात् धातोः इत्यर्थः। पुनः द्वितीयः नियमः, तत्र एकनिमित्तम्। अत्र किं विधीयते? यत् प्रत्यय विधायकं सूत्रम्। पोरधुपदादिति यत् प्रत्यय विधायकं सूत्रम्। तत्र यत् प्रत्ययः विधीयते अनेन सूत्रेण। पोरधुपदादिति तत्र यत् प्रत्यय विधायकं सूत्रम्। तत्र एवमस्ति, अचो यत् इति सूत्रादि यत् इति अनुवर्तते, तदुक्तं मया। तत्र एवमस्ति, पवर्गान्तात् इति एकं निमित्तम्, अकारोपधत्वम् इति द्वितीयं निमित्तम्। तस्मिन् धातौ उपधायाम् अकारः भवेत्। अकारोपधत्वम्, उपधा इति अलोन्त्यात् पूर्व उपधा, भवन्तः जानन्ति, अलोन्त्यात् पूर्व उपधा। तत्र उपधायां कः वर्णः स्यात्? उपधायाम् अकारः स्यात्, ह्रस्वः अकारः स्यात् उपधायां। तर्हि निमित्तद्वयं, किं निमित्तद्वयमस्ति? तत्र प्रथमं निमित्तं नाम पवर्गान्तधातु, अनन्तरं द्वितीयं निमित्तं नाम किं भवति? अकारोपधत्वं, ह्रस्व अकारोपधत्वं। यदि एतद्द्वयमस्ति तर्हि तस्मात् धातोः किं भवति? यत् प्रत्ययः भवति इत्यर्थः। पवर्गान्तात्, काशिकां पश्यामः, पवर्गान्तात् धातोः अकारोपधात् यत् प्रत्ययः भवति। इदं सूत्रं ण्यतः अपवादः अस्ति। अयं प्रत्ययः ण्यतः अपवादः। ण्यतः अपवादः इत्युक्ते कस्य ण्यतः? ऋहलोर्ण्यत् इति अग्रे वक्ष्यमाणं सूत्रम्। ऋहलोर्ण्यत् इति वक्ष्यमाणं सूत्रं, तस्य अपवादः अस्ति एषः। किमर्थं? कारण सर्व हलन्तधातुभ्यः ण्यत् भवति इति अस्ति। ऋहलोर्ण्यत् इत्यत्र सर्वेभ्यः हलन्तधातुभ्यः ण्यत् प्रत्ययः भवति। इदमपि हलन्तधातुः अस्ति, पवर्गान्तमस्ति, पवर्गः अन्ते अस्ति। तर्हि अत्र भवति इति अपवादः भवति। अनन्तरम् अपवादः भवति चेत् अस्माकं नियमः अस्ति, अपवादः अपि भवति, उत्सर्गः अपि भवति, वा स्वरूपो अस्त्रियां। परन्तु यत्र असरूपप्रत्ययः भवति चेत् अत्र असरूपत्वं नास्ति। किमर्थं? तत्र यत् इत्यत्रापि यकारः एव अवशिष्यते, ण्यत् इत्यत्रापि यकारः एव अवशिष्यते। तेन कारणेन अत्र स्वरूपता अस्ति चेत् किं न भवति? तत्र द्वयमपि न भवति, उत्सर्गोऽपि भवति, अपवादोऽपि भवति इति न। यदा असरूपः भवति चेत् उत्सर्गोऽपि भवति, अपवादोऽपि भवति, अन्यथा न भवति इति अस्माभिः मनसि स्थापनीयम्। तर्हि तत्र तदेव अस्ति। सिद्धान्तकौमुद्यां किञ्चित् इतोपि शार्ट् अस्ति विवरणं। तत्र पश्यतु, पवर्गान्तात् अदुपधात् यत् स्यात् इति तत्र सूत्रार्थः समानमस्ति। तत्र यदुक्तं तदेव अस्ति, भवन्तः अत्र द्रष्टुं शक्नुवन्ति। तत्र पश्यतु, पवर्गान्तात् अदुपधात् यत् स्यात् इति अस्ति, ण्यतः अपवादः। कायां किञ्चित् विस्तृतं विवरणमस्ति, तेन कारणेन अहं कुत्रचित् काशिकां फॉलो करोमि। तत्र किमर्थम् इत्युक्ते विवरणं किञ्चित् इतोपि स्पष्टमस्ति। पवर्गान्तात् अदुपधात् यत् स्यात् ण्यतः अपवादः इति अस्ति। तर्हि स्पष्टमस्ति। इदानीम् एतस्मिन् विषये अधिकविवरणं करणीयं नास्ति, कारणं भवन्तः जानन्ति। तत्र वयं पश्यामः, अस्माकं हस्ते किं रूपमस्ति। तत्र कः धातुः तत्र उदाहरणाय दत्तः अस्ति? शप्यम् इति अस्ति। अनन्तरं पुनः द्वितीय धातुः अस्ति
द्वितीयमस्ति तत्र लभ्यम् लभ्यम्। इति अस्ति, लभ्यम् इति अस्ति धातुद्वयं। तत्र वयं पश्यामः, धातुद्वयं पश्यामः, एकैकं धातुं स्वीकृत्य वयम् अग्रे गच्छामः। प्रथम धातु अस्ति एकनिमेषः, शप, शप धातु, सत्यं खलु? शप इति धातु अस्ति, शप धातु। अत्र शप धातु अपि उभयत्र अस्ति। शप धातु आक्रोशे इत्यर्थे अस्ति शप धातु। तत्र भुवादिगणे अपि शप धातु अस्ति, अनन्तरं दिवादिगणे अपि शप धातु अस्ति। तत्र पश्यतु, अत्र शप्यम् इति तत्र वयं पश्यामः, भुवादिगण धातु शप धातु। तत्र उभयतापि रूपं भवति शप धातोः, कारणम् उभयपदी अस्ति शप धातु। तत्र एकनिमेषः भवति, वयं तावत्पर्यन्तं प्रक्रियां पश्यामः। शप धातु प्लस कः प्रत्ययः भवति? यत् प्रत्ययः भवति। तत्र किमपि नास्ति, तत्र स्पष्टमस्ति शप अनन्तरं या, तदनन्तरं किमपि नास्ति, तत्र केवलं वर्णयोजनं करणीयं। शप्यम् इति रूपं भवति। तत्र पश्यतु, किमपि तत्र विशेषनियमः नास्ति, अर्थात् केवलं शप्यम् इति रूपं भवति। स्पष्टं? तत्र किमपि यदा प्रक्रिया अत्यन्तं सरला अस्ति। शप धातु, शप धातोः तत्र यत् प्रत्ययः पश्यतु, अत्र भवतां पुरतः इदानीं शप धातु दृश्यते। शप आक्रोशे इति धातु अस्ति। तत्र किमस्ति, तत्र स्वरित इत्यस्ति। अत्र शप इति अकारः अस्ति, तत्र स्वरितवर्णः, स्वरितस्वरः तद् इत्यस्ति इति कृत्वा तत्र उभयपदी भवति। स्वरितञ्जितः कर्तृभिप्राये क्रियाफले इति सूत्रं स्मरतु। भ्वादिगणे अस्ति उभयपदी सकर्मकधातु अनिट्। तर्हि तत्र रूपं पश्यतु, शपति शपतः शपन्ति इति रूपं भवति। शपते शपेते शपन्ते इति रूपं भवति। तर्हि तत्र एता रघुवंशे प्रजेति त्वां शशापसा इति शप धातोः प्रयोगः एषः। पश्यामः अग्रे। तत्र एवमस्ति। इदानीं स्पष्टं, तत्र शप धातोः विषये स्पष्टमस्ति। तदनन्तरं द्वितीय धातु अस्ति, किमस्ति? लभ धातु अस्ति, लभ धातु अस्ति। तत्र पूर्णधातु किञ्चित् दीर्घमस्ति, पूर्णधातु किञ्चित् दीर्घमस्ति। तत्र पश्यतु, डुलभश् प्राप्तौ इति धातु अस्ति। वस्तुतः वयं लभ लभ इति वदामः, परन्तु मूलधातु अस्ति डुलभश् इति धातु अस्ति। डुलभश् इति प्राप्तौ इत्यर्थे आत्मनेपदी धातु, सकर्मक धातु अनिट् अस्ति। लभते लभेते लभन्ते, लभसे लभेते लभन्ते इति रूपं भवति। तावदेव तत्र वक्तव्यमस्ति। अग्रे गच्छामः। तत्र लभ धातोः तत्र लभ्यम् इति रूपं भवति। तत्र एकः विषयः पृष्टः अस्ति, ततः आदौ विवरणं कृतवान्। तत्र प्रश्नः एषः, तत्र यदा यदा तत्र एवमस्ति, दर्शयामि। तत्र तदहम् आदौ वस्तुतः एतं विषयमहं पूर्वमेव सूचितवान् अस्मि, तेन कारणेन भवते अस्मिन् विषये संशयः न भवति। तत्र पश्यतु, यत् अस्ति, अनन्तरं तत्र ण्यत् अस्ति, यत् अपि अस्ति, अनन्तरं ण्यत् अपि अस्ति। तेन कारणेन तत्र एकः प्रश्नः अस्ति, अर्थात् तत्र द्वयोः सरूपता नास्ति खलु। तर्हि सरूपता नास्ति चेत् कथं भवति? तत्र ण्यत् इति भिन्नमस्ति, यत् इति भिन्नमस्ति, तत्र सरूपता तु नास्ति। तर्हि वैकल्पिकनियमः भवति खलु, वासरूपो अस्त्रियाम् इति प्रश्नः। तस्य उत्तरमस्ति तत्र दत्तमस्ति, न अनुबन्धकृतम् असारूप्यम् इति। एतदहम् आरम्भदिने भवन्तम् उक्तवान्। यदा वस्तुतः यदा वयम् आरम्भं कृतवन्तः, तत्र अहम् उक्तवान्, सरूप प्रत्ययौ सरूपो वा न वा इति द्रष्टुं प्रथमम् अनुबन्धलोपः करणीयः। अनुबन्धलोपोत्तरं यदस्ति तस्य उपरि एव सरूपता असरूपता इति निर्णयः भवति, न अनुबन्धकृतम् असारूप्यम्।
अर्थात् अनुबन्धान् योजयित्वा असरूपः इति इदानीं पश्यतु अत्र असरूपता अस्ति अत्र यत् अस्ति अत्र ण्यत् अस्ति सरूपता नास्ति परन्तु तत्र अनुबन्धान् योजयित्वा सरूप असरूप निरूपणं न करणीयम् अनुबन्धलोपानन्तरमेव करणीयम् अनुबन्धाः नाम इत्संज्ञकवर्णाः अनुबन्धाः नाम इत्संज्ञकवर्णाः तदेव तत्र उक्तं न अनुबन्धकृतम् असारूप्यम् इति पश्यतु अत्र न अनुबन्धकृतम् असारूप्यम् इत्युक्ते अनुबन्धकृतम् असारूप्यं न अनुबन्धकृतम् असारूप्यं न अनुबन्धानां लोपानन्तरं स्वरूप असरूप निर्णयः करणीयः तर्हि वयम् अत्र पश्यामः पश्यतु अत्र यत् इत्यत्र वयं किं दृष्टवन्तः अनुबन्धस्य लोपं कुर्मः तर्हि किम् अवशिष्यते य इति अवशिष्यते रैट् रैट् इति वयम् अग्रे गच्छामः ण्यत् इत्यत्र भवन्तः अनुबन्धलोपं कुर्वन्तु नकारलोपः भवति अनन्तरं पुनः कस्य तकारस्य अपि लोपः भवति किम् अवशिष्यते य इत्युक्ते इदानीं पश्यतु अत्र सरूपः वा असरूपः वा सरूपः अस्ति चेत् वैकल्पिकनियमः न भवति केवलम् अपवादः एव भवति यत्र सरूपता भवति तत्र केवलम् अपवादः भवति यत्र असरूपः भवति तत्र उत्सर्गोऽपि भवति अपवादोऽपि भवति इति नियमः तर्हि यत्र सरूपता अस्ति तत्र केवलं किं भवति अपवादः भवति तर्हि अत्र यत्तपवादः वा ण्यत्तपवादः वा अस्मिन् सूत्रे यत्तपवादः कारणं ऋहलोर्ण्यत् इति ण्यत् सामान्यम् उत्सर्गः यत्तपवादः कारण शपुधातोः ण्यत् भवितुम् अर्हति तस्मिन् स्थाने यत् विधीयते इत्युक्ते यत् अपवादः ण्यत् उत्सर्गः ण्यत् अपवादः क्षम्यतां ण्यत् उत्सर्गः यत् अपवादः तर्हि तेन कारणेन अत्र अपवादः भवति तत्र नियमः अस्ति न अनुबन्धकृतम् असारूप्यम् इति परिभाषा न अनुबन्धकृतम् असारूप्यम् इति परिभाषा अस्ति एतद् परिभाषेन्दुशेखरे निर्दिष्टा परिभाषा वाचिनिका परिभाषा अस्ति तत्र परिभाषेन्दुशेखरे एषा परिभाषा विवृता अस्ति नागेशभट्टेन अतः न ण्यत् इति अस्ति अतः न ण्यत् किञ्चित् पाकादि यत्र पाकादिकं चलन्ति ते कृपया किञ्चित् कोऽपि वाहनेपि उपविशति अस्तु अहं मम सर्वदा निवेदनमस्ति भवतां पुरतः एकवारं पुनरपि तद् अहं रिपीट् करिष्यामि यावत् शक्यं भवन्तः वीडियो आन् कृत्वा स्थापयन्तु तेन वर्गस्य सीरियस्नेस् भवति ध्वनिः म्यूट् स्थापयतु यदि अहं वारं वारं तत् किमर्थं मम कृते नास्ति कारणम् अहं भवन्तः उद्घाटयन्ति चेदपि अहम् इतः अन्तं द्रष्टुं न शक्नोमि भवन्तः तथा न चिन्तयन्तु महोदयः मां पश्यति इति अहं निद्रां करोमि इति तथा न अहं भवन्तं द्रष्टुं न शक्नोमि सत्यं वदामि अहं सत्यं न वदामि किमर्थम् इत्युक्ते मम स्क्रीन् मध्ये द्वित्राणां चित्राणि एव दृश्यते अन्यद् मम पूर्ण स्क्रीन् मम टेक्स्ट् एव दृश्यते परन्तु भवन्तः तत् सीरियस् भवन्ति अर्थात् भवते एकं फील् प्राप्नोति यदि यः कोऽपि वा बहु कष्टमस्ति मा करोतु अन्यथा यावत् शक्यते भवताम् उत्साहवर्धनाय वदामि अस्तु अतो न ण्यत् इति अस्ति अतः न ण्यत् इति उक्तम् अर्थात् अत्र स्वरूपः अस्ति तेन कारणेन तत्र ण्यत् न भवति ण्यत् न भवति यत् भवति तव्यादयस्तु स्युरेव तव्यप्रत्ययः तु भवत्येव तव्य इत्यादिकं भवति कारणं तत् सर्वं भिन्नमस्ति असरूपमस्ति तत् भवत्येव तत्र एतावत् तत्र एतस्य सूत्रस्य विवरणं सरलं सूत्रं वयम् अग्रे गच्छामः इदानीं वयं किञ्चित् वेगेन अग्रे गन्तुं शक्नुमः कारणम् इदानीं भवते शास्त्रप्रवेशः तु जातः इदानीं कथं प्रक्रियाः चलन्ति इति भवन्तः इदानीं जानन्ति तेन कारणेन वयं किञ्चित् इतोपि वेगेन गच्छामः अग्रिमं सूत्रमस्ति आङो इ इति अग्रिमं सूत्रमस्ति भवतां पुरतः आङो इ इति सूत्रमस्ति
तत्र पश्यामः वयं तत्र आङुङि इति अस्ति खलु सूत्रम् आङुङि तत्र आङः इति एकं पदं तत्र एकनिमेषः तत्र सूत्रं न आगतम् इतोपि आ अनन्तरं कः वर्णः ङो इति एकवारं टैप् कर्तुं मम कंप्यूटर् सहकार्यं न करोति। अध्यायशः अपि आगन्तुं शक्यते वा? अध्यायशः अपि आगन्तुं शक्यते। यथा एतत् सप्तमाध्याये प्रथमपादे सूत्रमस्ति। सप्तमाध्यायस्य अस्ति, सप्तमाध्यायस्य सूत्रम् अस्ति, चिन्ता नास्ति, अहं करिष्यामि। एकनिमेषः 2845 आङो इ इति सूत्रम् आगतम्। इदानीं भवन्तः द्रष्टुं शक्नुवन्ति आङः इति पञ्चमी एकवचनम्, इ इति सप्तमी एकवचनम्। आङः इति पञ्चमी एकवचनं दृश्यते तत्र, तदनन्तरं पुनः अग्रिममस्ति इ इति अस्ति। इ इति तत्र दत्तमस्ति। इ इत्यस्य तत्र तत्र एवमस्ति, प्रथमः शब्दः आङः इति अस्ति। आङः इति आङ् इति उपसर्गः, आङ् इति उपसर्गः, आङ् इति उपसर्गात् इत्यर्थः। आङः इत्युक्ते पञ्चमी एकवचनम्। आङ् इति उपसर्गात् इत्यर्थः भवति। आङ् इति उपसर्गात्। पश्यतु, प्रकरणं किञ्चित् भिन्नमस्ति। तत्र नुमागमविधायकं सूत्रम् एतत्। नुमागमविधायकं सूत्रं। विषयः अस्माकम् इदानीं वयं स्मः इदानीं सप्तमाध्यायस्य प्रथमपादे। भवन्तः तत् सर्वदा अहं भवन्तं वदामि, अस्माकं प्रकरणं चलति कुत्र, कस्मिन् अध्याये? तृतीय अध्याये अस्माकं प्रकरणं चलति। मध्ये मध्ये सिद्धान्तकौमुद्यां यदा प्रक्रियानिमित्तं कुत्रचित् किं भवति, तत्र एवं प्रक्रियाः दर्शयन्ति तत्र, अर्थात् तद् अस्माकं यदा यदा प्रवृत्तिनिमित्तं तत्र रूपसिद्धिनिमित्तं च तत्र कुत्रचित् एवं भवति, प्रक्रियाः तत्र दर्शयन्ति इत्यर्थः। भिन्न भिन्न प्रक्रियाः तत्र वयम् अग्रे गच्छामः। इदानीम् अस्माकं पुरतः अस्ति आङः इ। आङः इति आङ् इति उपसर्गात्, इ इति तत्र किञ्चित् एवमस्ति, तत्र यकारः इति तत्र इ इति सप्तमी निर्देशः अस्ति। तत्र यकारादिप्रत्यये परे इति आदौ प्रत्यये परे इति अर्थः भवति, परन्तु तत्र विषयसप्तमी इत्युच्यते। विषयसप्तमी इत्युक्ते तत्र कः अर्थः भवति, तस्य किञ्चित् भिन्नः अर्थः अस्ति। यादौ प्रत्यये परे इत्युक्ते यादौ इति प्रत्ययागमनपूर्व यकारादिप्रत्यये विवक्षिते इति अर्थः स्वीकरणीयः। तत्र यादि प्रत्यये यादौ प्रत्यये विवक्षिते अर्थात् प्रत्ययकरणात् पूर्वमेव नुमागमः भवति। अत्र प्रत्ययकरणात् पूर्वमेव नुमागमः भवति अत्र इति तस्य विशेषः। सामान्यतः वयं किं कुर्मः, यादौ प्रत्यये परे इति प्लेन् वयं वदामः चेत् प्रथमं धातु, तदनन्तरं प्रत्ययः, तं प्रत्ययं निमित्तीकृत्य तत्र नुमागमः इति भवति। परन्तु अत्र तथा नास्ति। अत्र प्रत्ययस्य विषये नुमागमः भवति इति अस्ति। तदेव विषयसप्तमी इत्युच्यते। प्रत्ययस्य विषये इत्युक्ते यदा विवक्षा अस्ति, अर्थात् अग्रे भवान् यकारादि प्रत्ययं करोति इति विवक्षा अस्ति, वक्तुम् इच्छा अस्ति। विवक्षायां किं भवति इत्युक्तं, विवक्षायां नुमागमः भवति इत्युक्ते प्रत्ययकरणात् पूर्वमेव किं भवति, प्रत्ययकरणात् पूर्वमेव नुमागमः भवति इति तस्य आशयः। यदा विषयसप्तमी इति यत्र कुत्रापि दृश्यते तर्हि तत्र एवम् अस्माभिः अवगन्तव्यं, तत्र किम् अवगन्तव्यं, यदा अग्रे यकारादिप्रत्ययः तत्र भवेत्, यकारादिप्रत्ययस्य विवक्षा अस्ति इति अस्माभिः चिन्तनीयं। तदर्थमेव विषयसप्तमी इत्युच्यते। तत्र एवमस्ति,
यदा पश्यतु तत्र अनुवृत्तिः अस्ति लभेः इति लभ्यधातोः विषये अयं विषयः लभेः इति अनुवर्तते लभेश्च इति सूत्रम् तर्हि लभधातोः विषये इदं सूत्रं प्रवर्तते लभेश्च इति तत्र सूत्रात् लभेश्च इति सूत्रात् तत्र लभेः इति अनुवर्तते तदनन्तरं नुम् इति अनुवर्तते इदितो नुम् धातोः इति सूत्रम् एतत् सूत्रं भवन्तः जानन्ति अहम् इतः पूर्वमपि उक्तवान् अस्मि इदितो नुम् धातोः इति सूत्रात् नुम् इति अनुवर्तते एवं तत्र इदितो नुम् धातोः इति नुम् तदनन्तरं लभेः इति अनुवृत्य आङः लभेः इ नुम् इति भवति तत्र इत्युक्ते पश्यतु अत्र आङ् उपसर्गपूर्वक लभ इत्यत्र यकारादिप्रत्ययस्य विषये अर्थात् अग्रे यकारादिप्रत्यये विवक्षिते किं भवति नुमागमः भवति इत्यर्थः नुमागमः भवति इति तस्य आशयः नुमागमः भवति चेत् तत्र पश्यामः पुनरपि तत्र आङ् उपसर्गात् अस्य वयम् उदाहरणं तु मनोरमातः अत्र भिन्नभिन्न उदाहरणानि दत्तानि सन्ति यदा पश्यतु आलम्भ इति तत्र आलम्भ इति भवति आलम्भ इति धातुः भवति अत्र पश्यामः प्रक्रियां तु अहं दर्शयामि चिन्ता न करणीया तत्र ण्यत् प्रत्ययः भवति पश्यामः मनोरमा आङः उत्तरस्य लभेः यकारादिप्रत्यय विषये नुमागमः भवति इति काशिका आङः उत्तरस्य लभेः यकारादिप्रत्यय विषये नुमागमः भवति इति अस्ति सिद्धान्तकौमुद्याम् आङः परस्य तत्र लभेः नुम् स्यात् अजादौ प्रत्यये विवक्षिते इति अस्ति तत्र उदाहरणमस्ति आलम्भ्यो गौः इति अस्ति आलम्भ्यो गौः इति तस्य उदाहरणमस्ति यदा आलम्भ्यः इति शब्दः सामान्यतः तत्र यदा यदा यागेषु आलम्भ्यः गौः इति तत्र आलम्भं कर्तुं योग्यम् इत्यर्थे तत्र प्रयोगः भवति आङ्पूर्वक लघु धातोः भवति तत्र वेदे एतेषाम् उपयोगः भवति एतस्य शब्दस्य पश्वालम्भनम् इत्यादि प्रयोगाः भवन्ति तत्र तत्रत्य एकः शब्दः एषः तत्र प्रक्रियां वयं पश्यामः एतस्य पश्यतु कथं भवति इति मूलतः अस्माकं हस्ते अस्माकं पार्श्वे आ इति उपसर्गः तदनन्तरं तत्र लभ इति धातुः अस्ति पश्यतु लभ धातुः अस्ति आ उपसर्गः आङ् इत्यत्र नकारस्य लोपः भवति तर्हि आ इति उपसर्गः लभ धातुः अस्ति तर्हि अस्माकम् इदानीम् अग्रे ऋहलोर्ण्यत् इति तत्र अत्र सूत्रं किमपि वा भवतु अस्माभिः यत् प्रत्ययः करणीयः इति अस्माकं मनसि विचारः अस्ति अर्थात् विवक्षा अस्ति इदानीं कृतं नास्ति प्रत्ययः कृतः नास्ति केवलं विवक्षा अस्ति एषः तदर्थमेव विवक्षा अस्ति इति दर्शयितुमेव अहम् अत्र किञ्चित् दूरे स्थापयामि एतं किमर्थं ब्राकेट् मध्ये किमर्थं स्थापितवान् इत्युक्ते मम आशयः नाम इदानीं कृतं नास्ति भविष्ये करिष्यामि इति मम मनसि अस्ति विवक्षां दर्शयितुम् अहं यत् इति अत्र पार्श्वे स्थापितवान् तर्हि विवक्षा अस्ति इदानीम् अर्थात् यत् विवक्षा अस्ति यत् विवक्षा भवति चेत् तत्र धातोः नुमागमः भवति कस्य धातोः लभ धातोः अत्र नुमागमः भवति चेत् किं भवति पश्यामः तत्र आ अनन्तरं ल अनन्तरं नुमागमे तु बाकी अन्य सर्वं लोभः भवति चेत् तत्र किं भवति एवं भवति आ नुमागमः मित् अस्ति खलु नुमागमः मित् अस्ति तर्हि अलोन्त्यात् पूर्वम् अमितजोन्त्यात् परः इति नियमेन तत्र लकारोत्तरं भवति अकारोत्तरं भवति नकार तर्हि ल न भ इति अभवत् तर्हि नेक्स्ट् किं भवति नेक्स्ट् भवति आ अनन्तरं वदन्तु किं भवति ल नश्चापदान्तस्य झलि इति सूत्रेण तत्र अनुस्वारः भवति
तर्हि किं भवति अनुस्वारः भवति चेत् एवं भवति राइट भवन्तः अपि वक्तुं शक्नुवन्ति आलम्भ भवति इदानीं देन् नेक्स्ट किं भवति अनुस्वारस्य इदानीं किं भवति अनुस्वारस्य यै परसवर्णः इति सूत्रेण तत्र किं भवति अनन्तरं मकारः भवति अनन्तरं भकारः भवति पश्यतु तर्हि इदानीं किम् अभवत् आ लम् आलम्भ इति भवति राइट आलम्भ इति भवति इदानीं पश्यतु इदानीं वयं किं कुर्मः यत् आनयामः अत्र यत् नास्ति यकारादि प्रत्ययः करणीयः अत्र वस्तुतः किं भवति नेत् भवति अत्र विहलोर् नेत् इति नेत् प्रत्ययः भवति अहं यत् इति कृतवान् परन्तु नेत् प्रत्ययः भवति आलम्भ इति अभवत् आलम्भ इति भवति चेत् अत्र वस्तुतः पवर्गान्तः अस्ति आलम्भ इति पवर्गान्तः अस्ति राइट अत्र अन्तिमः वर्णः कः अस्ति भकारः अन्तिमः वर्णः भकारः अस्ति चेत् पवर्गान्त धातुः अस्ति पवर्गान्त धातुः अस्ति चेत् पोरधुबधात् इत्यस्य अस्ति परन्तु तत्र अधुबधा नास्ति अत्र अधुबधा नास्ति कारणं भकारात् पूर्वं मकारः अस्ति अत्र भकारात् पूर्वं मकारः अस्ति अधुबधत्वं नास्ति पोरधुबधात् इति सूत्रस्य प्रवृत्ति अत्र न भवति इति कृत्वा तत्र किं भवति तत्र ण्यत् भवति ऋहलोर् ण्यत् इति सूत्रेण तत्र किं भवति ण्यत् प्रत्ययः भवति ण्यत् प्रत्ययः भवति चेत् तत्र किं भवति अहं तद् ण्यत् इति पूर्णम् इदानीं न करिष्यामि भवन्तः जानन्ति ण्यत् प्रत्यये अनुबन्धलोपे आलम्भ या इति भवति राइट भवन्तः यदा पुस्तके लिखन्तु तत्र ऋहलोर् ण्यत् इति सूत्रेण ण्यत् प्रत्ययस्य अनुबन्धलोपः नकारस्य अपि लोपः भवति तकारस्य अपि लोपः भवति तर्हि किं रूपं भवति आलम्भ या इति तत्र आलम्भ्य इति भवति रूपं भवति तत्र आलम्भ्य इति भवति इति पश्यतु अत्र इदानीं प्रश्नः एषः भवति इदानीं वयं रूपं पूर्णं कुर्मः आलम्भ्य इति भवति आलम्भ्य इति रूपं भवति किमपि जातं राइट किञ्चित् दुष्टम् आरब्धं वयं पश्यामः आ ल म भ्य आलम्भ्यस् इति भवति सकारस्य ऋत्वे विसर्गे किं भवति आलम्भ्यः इति रूपं भवति सुप्रत्ययः प्रथम एकवचने सुप्रत्यये ऋत्वे विसर्गे आलम्भ्यः इति रूपं भवति इदानीं विशेषः नाम अत्र एवमस्ति भवन्तः यदा कदाचित् एकं प्रश्नः भवति मनसि अरे अत्र यत् प्रत्ययः वा भवतु ण्यत् प्रत्ययः वा भवतु यत् प्रत्ययः वा भवतु ण्यत् प्रत्ययः वा भवतु रूपे तु भेदः नास्ति तत्र रूपं तु समानमस्ति कारणं या भवति एव अवशिष्यते खलु आलम्भ्यः भवति अन्यथा तु आलम्भ्यः इति भवति अन्यथा तु किं भवति उभयत्रापि आलम्भ्यः इति भवति ण्यत् भवति चेदपि यत् भवति चेदपि प्रत्ययः कोऽपि वा भवतु रूपे भेदः नास्ति समानमेव भवति तर्हि एतेन कः लाभः इत्युक्ते तत्र केवलम् एक एव लाभः अस्ति तत्र स्वरितविषयः भवति यदि यत् प्रत्ययः भवति चेत् स्वरे भेदः भवति तित्स्वरितम् इति अहम् आरम्भे उक्तवान् तकारः यदि इत् भवति तर्हि अत्र तित्स्वरितमिति स्वरितविधि भवति सस्वरितविधि अत्र अपेक्षितं नास्ति इति तत्र आलम्भ्यः इति रूपं भवति तावदेव अस्मिन् विषये वक्तव्यमस्ति आङो इ इति सूत्रं वयम् अत्र समापयामः आलम्भ्यः गौः इति तत्र उदाहरणं दत्तम् आलभ्यमिति पश्वालम्भन इति तत्र काश्चन क्रिया वैदिकसम्बन्धी क्रिया अस्ति अस्तु नाम आङः परस्य लभेः नुम् स्यात्
यादौ प्रत्यये परे विवक्षिते नुमि कृते अतुपथत्वाभावात् ण्यतेव अर्थात् आरम्भे वयं नुं कुर्मः नुं करणेन तत्र किं भवति नुं करणेन अत्र अतुपथत्वं नास्ति अर्थात् नुं यदा भवति अत्र उपधायां पुनः कः वर्णः आगतः इदानीं मकारः आगतः तेन कारणेन अदुपथत्वं नास्ति अकारोपथं नास्ति अकारोपधः नास्ति इति कृत्वा तत्र ण्यते एव भवति न पोरदुपदात् इति यत् इति तत्र नियमः आलम्भ्यो गौः इति तस्य उदाहरणम् आलम्भ्यो गौः इति विषयः समाप्तः अग्रिमं सूत्रमस्ति सप्तमाध्यायस्यैव सूत्रम् अग्रे गच्छति तत्र अस्ति अहमेतत् लघुधातु इतः पूर्वम् उक्तवान् इति कृत्वा अहं पुनः लघुधातोः विवरणं न कृतवान् कारणं लघुधातु वयम् इतः पूर्वमपि वयं लघुधातोः विषये चर्चां कृतवन्तः तेन कारणेन पुनः लघुधातोः विषयः नास्ति अनन्तरम् अग्रिमं सूत्रं 2843 अग्रिमं सूत्रमस्ति तत्र इदानीं क्षम्यतां 2846 right अग्रिमं सूत्रम् उपात् प्रशंसायाम् इति सूत्रम् उपात् प्रशंसायाम् इति अग्रिमं सूत्रं भवतां पुरतः अस्ति उपात् प्रशंसायां पंचमी एकवचनम् उपात् इति पंचमी एकवचनम् उपात् इति पंचमी एकवचनम् प्रशंसायाम् इति सप्तमी एकवचनम् तत्र एवमेवम् अस्ति उपात् प्रशंसायाम् इति अस्ति इति तो नुम् धातोः इति सूत्रात् नुम् इति अनुवर्तते अनुवृत्ति अस्ति तत्र इति तो नुम् धातोः इति नुम् तदनन्तरं तत्र लभेश्च इति सूत्रात् लभेः तदनन्तरं पुनः तत्र आङो इ इति सूत्रात् इ इति विषयसप्तमी अस्ति तर्हि किं भवति उप इति उपसर्गपूर्वात् लभेः प्रशंसायां यत्र प्रशंसार्थः भवति अर्थः कीदृशः भवति प्रशंसार्थे लभत उप उपसर्गपूर्वक लभधातु प्रशंसार्थे किं भवति यकारे यादि प्रत्यये विवक्षिते नुम् आगमः भवति तत्र किञ्चित् विशेषनियमः उप पश्यतु उप प्लस लभ इत्यत्र यकारादि प्रत्ययस्य विषये प्रशंसा अस्मिन् अर्थे अर्थात् यत्र प्रशंसा अर्थः भवति अन्यार्थे न भवति यदा भिन्ने अर्थे तु तथा नुमागमः न भवति प्रशंसार्थे किं भवति नुमागमः भवति इति तत्र सूत्रार्थः एवं भवति प्रशंसार्थः प्रशंसा इति अर्थः प्रशंसां दर्शयितुं तत्र साधु इति पश्यतु उपलम्भ्यः साधु सिद्धान्तकौमुद्यां सूत्रार्थः न दत्तः किमर्थं सूत्रार्थः स्पष्टः अस्ति इति कृत्वा उपात् परस्य तेन कारणेन वयं बालमनोरमां पश्यामः उपात् प्रशंसायां पश्यतु बालमनोरमायां एतस्य अर्थः दत्तः अस्ति उपात् परस्य लभेः नुं स्याद् यादौ प्रत्यये विवक्षिते प्रशंसायां गम्यमानायाम् इत्यर्थः प्रशंसार्थे गम्यमाने यत्र प्रशंसा इति अर्थः भवति प्रशंसार्थः भवति तत्र उप इति उपसर्गात् परस्य लभ धातोः नुम् आगमः भवति सूत्रार्थः बहु स्पष्टः तस्य उदाहरणं दत्तमस्ति उपलम्भ्यः साधुः इति उपलम्भ्यः साधुः इति उपलम्भ्यः साधुः इत्युक्ते साधुः प्रशंसनीयः इत्यर्थः साधुः इति सन्यासी सन्त किमपि प्रशंसनीयः इत्यर्थे सः उपलम्भ्यः इत्युक्ते सः प्रशंसनीयः इत्यर्थः तत्र एतस्मिन् विषयेपि इदानीं वस्तुतः मया अधिकविवरणं करणीयं नास्ति तत्र अत्र अस्ति सर्वं तत्र केवलं मया किं करणीयम् एवं करणीयं राइट भवन्तः जानन्ति इदानीम् उप राइट उपलम्भ इदानीं भवन्तः एतत् कर्तुं शक्नुवन्ति
प्रक्रियाम् उपलम्भ अनन्तरम् उपलम्भया तत्र अभवत् प्रक्रिया अभवत् उपलम्भ्यः इति प्रक्रिया भवति ण्यप्रत्ययः स्पष्टम् अन्य सर्वं समानं किमपि नास्ति आङ् इत्यस्य स्थाने उप इति उपसर्गः भवति केवलं तत्र उपात् प्रशंसायाम् इति सूत्रेण तत्र तत्र नुमागमः भवति नुमागमोत्तरं पुनः ण्यत् प्रत्ययः भवति ण्यत् प्रत्ययः भूत्वा उपलम्भया तत्र उपलम्भ्यः इति रूपं भवति उपलम्भ्यः इति रूपं भवति तत्र स्तुतौ किम् इति प्रशंसायाम् इति किमर्थम् इति प्रश्नः प्रशंसायाम् इति किम् इति प्रश्नः अत्र स्तुतौ किम् इति स्तुतौ किम् इत्यस्य प्रश्नस्य उत्तरं तत्र उक्तं तत्र किमुक्तं तत्र प्रशंसा उपलभ्यः समीपे तत्र एवमस्ति तस्य आशयः प्रशंसायाम् इति किमर्थं तर्हि तत्र अपरमस्ति तत्र उपलब्धुं शक्य इति उपलभ्यः इति रूपम् अर्थात् प्राप्तुं शक्यते इत्यर्थे प्राप्तुं योग्यः इत्यर्थे उपलभ्यः इति रूपं भवति तत्र प्रशंसार्थः नास्ति तत्र प्रशंसार्थः नास्ति यत्र प्रशंसार्थः नास्ति तत्र उपलभ्यः इति रूपम् यत्र प्रशंसार्थः अस्ति तत्र उपलम्भ्यः इति रूपं भवति इति रूपद्वयम् अन्यत्र तु किं भवति केवलं लभ्यः इत्येव रूपं भवति तत्र किं भवति लभ या अचोयत् इति लभ्य भवति तत्र पुनः तत्र किमपि नास्ति एवम् एवम् एवं उपलभ्यः तत्र उप इति उपसर्गः भवति उपलभ्यः इति रूपं भवति तत्र एतानि रूपाणि तु न भवन्ति राइट एवं भवति रूपं लभ उपलभ तत्र एवं भवति उपलभ्यः इति रूपं भवति राइट स्पष्टं स्यात् अर्थात् यत्र प्रशंसार्थः भवति तत्र नुमागमः भवति उपलम्भ्यः इति ण्यप्रत्ययः भवति यत्र प्रशंसार्थः नास्ति केवलं लभ धातोः एव अर्थः भवति तर्हि तत्र तु किं भवति नुमागमः नास्ति तत्र तु उपलभ्यः इति रूपं भवति उदाहरणद्वयं दत्तमस्ति अग्रे गच्छामः इदानीं वयं पुनः तृतीयाध्यायं प्रति पुनः प्रत्यागच्छामः इदानीम् अस्माकं विषयः कुत्र अस्ति तृतीयाध्यायं प्रति आगच्छामः तत्र शाकिसहोश्च इति सूत्रमस्ति शाकिसहोश्च इति सूत्रम् भवतां पुरतः अस्ति सूत्रं शाकिसहोश्च इति सूत्रं शकी इति सहोः इति अस्ति शकिसहोः इति एकं पदं च इति द्वितीयं पदं तत्र शकिश्च सह च तयोः इतरेतरयोगद्वन्द्वः द्वन्द्वसमासः अस्ति शकी सहोः इति तत्र द्वन्द्वसमासः शकी सहोः इति शकी सहोः इति तत्र किमस्ति द्वन्द्वसमासः इतरेतरयोगद्वन्द्वः शकिसहौ इति भवति शकिसहौ इति भवति तयोः शकिसहोः इति विग्रहवाक्यं च इति अव्ययम् इति तत्र अनुवृत्ति अस्ति किं किमस्ति तत्र अचोयत् इति सूत्रात् यत् इति अनुवर्तते अत्र किञ्चित् मुद्रणे दोषः अस्ति अचः इति अनुवृत्ति इति दर्शितमस्ति वस्तुतः अचः न यत् इत्यस्य तत्र अनुवृत्ति भवति अनन्तरं कृत् प्रत्ययः कृणति इति कृत् प्रत्ययः भवति अन्य सर्व प्रत्ययः परश्च आद्युदातश्च कृत्याः धातोः इति अधिकारः एते सर्वे अधिकाराः तत्र धातुद्वयं दत्तमस्ति एक धातु अस्ति किमस्ति शक इति धातु अस्ति अपर धातु अस्ति तत्र सह इति धातुद्वयम् एताभ्यां द्वाभ्यां शक धातोः अनन्तरं
शक्ल धातोः इति तत्र शक्ल शक्तौ शः मर्षणे इति अनयोः धातोः यत् प्रत्ययः भवति इति सूत्रार्थः यत् प्रत्ययः भवति इति तत्र काभ्यां धातुभ्यां तत्र शक्ल अनन्तरं शः तत्र वयं पश्यामः तत्र तत्र चिन्ता शक धातु अस्ति प्रथमं शक धातुं वयं पश्यामः शक धातु तत्र मर्षणे इत्यर्थे तत्र एतदस्ति स्वादि शक धातु दिवादिगणेपि अस्ति परन्तु तत्र शक इति भिन्न धातु अस्ति भवन्तः अत्र द्रष्टुं शक्नुवन्ति तत्र एतदस्ति अस्माकं धातु इदानीम् एतस्य विषयस्य शक्ल इति अस्ति मूलधातु किमस्ति शक्ल इति मूलधातु शक्तौ इत्यर्थे परस्मैपदी अकर्मकधातु अनिट् अस्ति तेन कारणेन तत्र तत्र कस्मिन् स्वादिगणे अस्ति तेन शक्नोति शक्नुतः शक्नुवन्ति इति रूपं भवति शक्नोषि शक्नुतः शक्नुतः शक्नोमि शक्नुवः शक्नुमः इति सिद्धरूपं भवति एतत्तु बहु प्रसिद्धधातुः अस्ति तेन कारणेन बहुत्र एतस्य प्रयोगः अस्ति तत्र भगवद्गीतायां शक्नोति इहैव यः सोढुं प्राक्शरीरविमोक्षणात् इति तत्र एकम् उदाहरणं तत्र भवन्तः अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् इति भगवद्गीतायाः उदाहरणानि अत्र दत्तानि सन्ति तत्र पश्यतु इदानीं शक धातोः अस्माभिः किमपि न करणीयम् अत्र बहु सरला प्रक्रिया शक धातोः किं भवति अनेन सूत्रेण प्रत्ययः भवति यत् प्रत्ययः भवति चेत् शक अनन्तरं प्लस या शक या किमपि नास्ति शाक्य अभवत् रूपम् एतावदेव अस्ति अत्यन्त सरलं शक इति शक्यं तत्र नपुंसकलिङ्गं रूपं दत्तमस्ति तेन कारणेन सुप्रत्ययस्य पुनः अम् इति आदेशः तत्र सुप्रत्ययस्य तत्सर्वं भवन्तः जानन्ति एतत् सर्वं मया पूर्वमुक्तं तेन कारणेन शक्यम् इति रूपं भवति शक्यम् इति एवं रूपं भवति शक्यम् इति नपुंसकलिङ्गे एवं रूपं भवति रैट् तदनन्तरं पुनः अग्रे वयं गच्छामः तत्र एवमस्ति एकनिमेषः मम एकनिमेषं किञ्चित् प्रतीक्षताम् तत्र अग्रिमधातु अस्ति तत्र किं धातु अस्ति सः इति धातु अस्ति सः धातोः प्रयोगः कथं भवति इति तदपि पश्यामः सः धातोः कथं प्रक्रिया इति वयं पश्यामः केवलं तत्र अधिकं नास्ति किमपि नास्ति तत्र करणीयं किमपि नास्ति भवन्तः जानन्ति हकारः तत्र सः धातु तत्र पश्यतु सः धातु मर्षणे अर्थे केवलं धातु परिचयार्थम् अहम् एतत् दर्शयामि तत्र पश्यतु शः इति भवति अहं पूर्वमेव उक्तवान् धात्वादेः शः सः भवति इति अस्ति धातोः यः आदौ शकारः भवति प्रक्रिया मध्ये तस्य सकारः भवति तर्हि भ्वादिगणे अस्ति सहते सहेते सहन्ते एतत् सहते सहेते सहन्ते इति भवन्तु पश्यन्तु क्रूरस्तस्मिन्नपि न सहते संगमं नौ कृतान्तः इति मेघदूते प्रयोगः चिरं न सहते स्थातुम् इत्यादि प्रयोगाः सन्ति सहते इत्यस्य भवन्तः जानन्ति अन्यत् किमपि वक्तव्यं नास्ति सः धातोः किं भवति एवमेवं भवति तत्र सः धातु प्रक्रिया सः इति भवति सः धातोः सह्यम् इति रूपं भवति सह्यम् इति रूपं भवति तत्र किमपि नास्ति सह्यम्
सह्यमिति रूपं भवति। सह्यमिति रूपं भवति। रैट्, तावदेव अस्ति। सह्यं, शक्यं, सह्यं समानमेव रूपमस्ति। तत्र अधिकभेदः किमपि नास्ति। अग्रे गच्छामः। इतोपि अग्रिमं सूत्रमस्ति गद मद चर यमश्चानुपसर्गे इति अग्रिमं सूत्रं। सूत्रं किञ्चित् दीर्घं सूत्रमस्ति। किमस्ति सूत्रं? गद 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 मद चर यमश्चानुपसर्गे इति तत्र सूत्रमस्ति। तत्र प्रथमः शब्दः गद मद चर यमः इति शब्दः। तदनन्तरं च इति अव्ययं, तदनन्तरम् अनुपसर्गे इति तृतीयं पदम्। एवं पदत्रयम् अस्मिन् सूत्रे अस्ति। गदश्च मदश्च चरश्च यम च तेषां समाहारद्वन्द्वः अस्ति गद मद चर यम इति। तत्र कथमस्ति? गद मद चर यम इति तत्र द्वन्द्वः। तस्मात् इति पंचमी एकवचनं। तस्मात् इत्यर्थे गद मद चर यमः इति। इत्युक्ते गद मद चर यम इत्येतेभ्यः धातुभ्यः किं भवति? यत् इति अनुवर्तते। अचो यत् इति सूत्रादि यत् इति अनुवर्तते। यत् इति अनुवर्तते। यत् इति अनुवर्तते चेत् पुनः कृत्। तर्हि गद मद चर यम इत्येतेभ्यः धातुभ्यः यत् प्रत्ययः भवति इत्यर्थः। इत्येतेभ्यः धातुभ्यः यत् प्रत्ययः भवति। यत् प्रत्ययः भवति चेत् पुनः तत्र एकः नियमः अभ्यस्तः। अनुपसर्गे इति अस्ति। उपसर्गरहिते इति। अर्थात् एतेभ्यः धातुभ्यः यत् भवति, परन्तु कीदृशः भवति धातु? अनुपसर्गे इति अस्ति। अनुपसर्गे इत्युक्ते उपसर्गरहितेभ्यः इति। तत्र काशिकां पश्यामः। गद व्यक्तायां वाचि, मदि हर्षे, चर गतिभक्षणयोः, यम उपरमे एतेभ्यः अनुपसर्गेभ्यः यत् प्रत्ययः भवति इत्यर्थः। उपसर्गरहित धातुभ्यः उपसर्गः न स्यात्। उपसर्गरहित धातुभ्यः किं भवति? यत् प्रत्ययः भवति। अत्रापि ण्यत्तः अपवादः। ण्यत् प्रत्ययस्य अपवादः अस्ति। अत्रापि ण्यत् प्रत्ययस्य अपवादः अस्ति। कारणं गद मद चर यम एते सर्वे हलन्तधातवः। एते सर्वे हलन्तधातवः। तर्हि नियमानुसारं तत्र हलन्तधातुभ्यः ऋहलोर्ण्यत् इति ण्यत् प्रत्ययः भवितुमर्हति। परन्तु अत्र किं भवति? अत्र विशेषविधिः अस्ति। अपवादः अस्ति यत् प्रत्ययः। तेन कारणेन तत्र एवं तत्र रूपे भेदः भवति। तद्वयं पश्यामः। इदानीं सिद्धान्तकौमुद्यां तु अर्थः तु न दत्तः। किमर्थम् इत्युक्ते अर्थे स्पष्टता अस्ति इति कृत्वा। परन्तु तत्र अस्ति, कुत्र? काशिकायाम् अस्ति। भवन्तः एतम् अर्थं नोट् कृत्वा स्थापयितुं शक्नुवन्ति। एतत् प्रत्यय अर्थात् अनुपसर्गेभ्यः यत् प्रत्ययः भवति इति मनोरमायामपि स्यात्। पश्यतु, मनोरमायाम् अस्ति गद मद एतेषां द्वन्द्वः। अनुपसर्ग इति सप्तमी पंचम्यर्थे एभ्यः अनुपसर्गेभ्यः यद् इत्यर्थः। ण्यतः अपवादः इति एतत् सर्वं मया विवृतं। तत्सर्वं मनोरमायाम् अस्ति। तत्र सर्वनियमाः तत्र उक्ताः सन्ति। गद मद चर यम इति एकं रूपं पश्यामः। तदनन्तरं तु समानमेव अन्यत् सर्वं। केवलम् एकरूपं वयं पश्यामः। किमस्ति? गद इति पश्यामः। गद धातु व्यक्तायां वाचि इत्यर्थे गद धातोः गद धातु उभयदापि अस्ति, चुरादिगणेपि अस्ति। गद धातु गददेव शब्दे इति अस्ति। परन्तु अस्माकं धातु अस्ति अत्र गद व्यक्तायां वाचि इति। गद व्यक्तायां वाचि इति अस्माकं विषयः। यदा भवन्तः जानन्ति गदति गदति गततः गदन्ति इति। गदति इत्युक्ते वदति इत्यर्थः। गदति इति वदति इति सामान्यः। निगदति इत्यादिकं भवन्तः श्रुतवन्तः। निगदति इति उच्यते। निगदति, न्यगादीत्
इत्यादि शब्दाः तत्र तत्र वदति जगाद इत्यादि शिशुपालवधे अस्ति जगाद भूयो जगदेकनाथः इति जगाद उक्तवान् इत्यर्थे जगाद उक्तवान् इत्यर्थे रघुवंशे तत्र प्रयोगः जगादाग्रे गदाग्रजम् इति शिशुपालवधम् तथा अस्ति तर्हि प्रक्रिया किमपि नास्ति प्रक्रियायां किं भवति यत् प्रत्ययः भवति प्रक्रिया तु अत्यन्तं सरला अस्ति गद इति भवन्तः वदन्तु गद इति धातु अनुपसर्गः अस्ति अत्र उपसर्गः नास्ति उपसर्गरहित धातु तर्हि तस्मात् कः प्रत्ययः यत् प्रत्ययः यत् प्रत्ययः यत् प्रत्ययः भवति यत् प्रत्ययः यत् प्रत्ययः पुनः तस्य तकारस्य लोपः भवति तकारस्य लोपः भवति तकारस्य लोपः भवति चेत् गदया इति भवति तदनन्तरं पुनः अग्रे गच्छामः गद्य इति रूपं भवति गद्यः गद्यः इति भवति गद्यः इति रूपं भवति गद्यः अत्र नपुंसकलिङ्गे अस्ति इति कृत्वा वयम् एवं पश्यामः गद्यम् इति रूपं भवति गद्यम् अर्थात् वक्तुं योग्यम् इत्यर्थे भवति तत् वक्तुं योग्यम् इत्यर्थे गद्यम् इति शब्दः भवति नपुंसकलिङ्गे गद्यम् इति भवति तदनन्तरं पुनः अग्रिमः शब्दः अस्ति तत्र अग्रिमधातुः अस्ति मद इति धातुः अस्ति कः धातुः अस्ति मद धातु मद धातोः कः अर्थः भवति मध्यमिति मदि हर्षग्लेपनयोः इति धातु मद धातु हर्षग्लेपनयोः इति तत्र धातुः अस्ति मद धातोः मदति मततः मदन्ति इति स्वरूपं भवति निमिषद्वये आगच्छामि महोदय निमिषद्वये आगच्छामि तत्र मदति मततः मदन्ति मदसि मदतः मदथ मदामि मदावः मदामः इति तत्र टू एन्जॉय टू बी हैप्पी टू बी टायर्ड इत्यादि भिन्न भिन्न अर्थे मदति इति प्रयोगः भवति तत्र तत्र तर्हि मद इति धातोः मध्यम् इति रूपं भवति मध्यम् इति रूपं भवति इतोपि एकः धातुः अस्ति चर् चर् धातुः अस्ति चर् धातोः विषये अपि किञ्चित् वदामः चर् धातुमपि पश्यामः वयं चर् धातु पश्यामः चर् धातु कुत्र बहु चर् धातुः अस्ति केवलं भवन्तः पश्यन्तु चर् गतौ चर् संशये चर् भिन्न भिन्न एतदस्ति तर्हि अस्माकं तु चर् गतौ चर् गतिभक्षणयोः इति धातु गतिभक्षणयोः इति भवति चरति इति चलति इति गति गच्छति इति अर्थः अस्ति चरति इति गावः चरन्ति तत्र ते भक्षणं कुर्वन्ति इत्यर्थः यदा गोचारणम् इत्यादिकप्रयोगः अस्ति खलु तत्र चरति इत्यस्य भक्षणम् इत्यर्थः तत्र एवमस्ति यदा यद्यदाचरति श्रेष्ठः तत्तदेवेतरो जनः इति तत्र यदिच्छन्दो ब्रह्मचर्यं चरन्ति इति चचारसानुच शान्तः इति कपयः चेरुरार्थस्य इत्यादि प्रयोगाः भवन्ति तदर्थं कर्म कौन्तेय मुक्तसंग समाचर इति भिन्न भिन्न प्रयोगाः भवन्ति चर् धातोः उभयत्र भक्षणे अर्थे भी अस्ति गत्यर्थे भी अस्ति एवं तत्र प्रयोगः भवति तर्हि चर् धातोः यत् प्रत्यये किं रूपं भवति चर्यम् इति भवति एतादृशमेव रूपं भवति चर् यत् चर् या चर्य सुप्रत्ययः अमादेशे पूर्वरूपे चर्यम् इति रूपं भवति चर्यम् इति रूपं भवति तावदेव तत्र वक्तव्यमस्ति अस्मिन् समये तदनन्तरं तत्र दलप्रयोजनमस्ति तत्र वार्तिकमस्ति इतोपि अगे चरेराङि चागुरौ इति वार्तिकं तेन वार्तिकेन सह वयं श्वस्तनवर्गस्य आरम्भं कुर्मः।